विचिन्त्य वक्तव्यम्। कश्चन ग्रामः, तत्र निवसति स्म कश्चन वृद्धः। तस्य प्रतिवेशी आसीत् कश्चन युवकः। युवकस्य नाम मेधांशः इति। मेधांशस्य तस्य वृद्धस्य च सम्बन्धः उत्तमः न आसीत्। एकस्मिन् दिने ग्रामधनिकस्य गृहे चौर्यमभवत्। मेधांशेन एव एतत् कृतमिति ग्रामे सर्वत्र पुनः पुनः सर्वान् अकथयत् वृद्धः। ग्रामीणाः तस्य वचने विश्वासं प्राप्तवन्तः। अतः ते आरक्षकान् उक्त्वा युवकस्य बन्धनं कारितवन्तः। परम् अधिकारिणः यदा अस्य चौर्यस्य सत्यासत्यतां परीक्षितवन्तः तदा ज्ञातं यत् अयं तरुणः दोषरहितः इति। अतः युवकः कारागारात् मुक्तः अभवत्। परं ग्रामीणानां हृदये तस्य युवकस्य विषये यथा पूर्वम् आदरः न दृष्टः। ते तेन सह सम्भाषणविषये सङ्कोचम् अनुभूतवन्तः। युवकः ग्रामीणानाम् एतेन व्यवहारेण आहतः खिन्नः च अभवत्। सः वृद्धम् अभाययत्, तव कारणतः एव ग्रामे मम विषये अनादरः समुत्पन्नः अस्ति। अहं त्वां हनिष्यामि, पश्य इति। एतत् असहमानः वृद्धः राजानं दृष्ट्वा, अयं दुष्टः त्वां हनिष्यामि इति मां भाययति इति अवदत्। नृपः तरुणम् आनाय्य तदीयं कथनमपि अशृणोत्। अन्ते सः वृद्धमुक्तवान्, आदौ दोषः तु भवता एव कृतः। तस्य परिणामरूपेण अयं युवकः भायनम् अकरोत्। अतः उभौ अपि परस्परं क्षमायाचनां कुर्यताम् इति। राज्ञः एतं निर्णयं पुरस्कुर्वन् युवकः तु क्षमायाचनं कृतवान्। परं क्षमायाचनां निराकुर्वता वृद्धेन उक्तं, महाराज, अहं किमर्थं क्षमायाचनं करवाणि? अस्य चौर्यकर्मणः वार्ता मया तु सम्पूर्णे ग्रामे नैव प्रसारिता। नृपः उक्तवान्, अस्य युवकस्य विषये भवान् यत् उक्तवान् तत् युक्तमेव। भवतः एतम् एव आशयं कृपया एकस्मिन् कागदे लिखित्वा ददातु इति। वृद्धः एकस्मिन् कागदे स्वस्य आशयं लिखित्वा नृपाय दत्तवान्। नृपः तत् कागदम् अनेकशः खण्डयित्वा वृद्धाय दत्त्वा उक्तवान्, इमान् खण्डान् बहिः गत्वा पवने क्षिप इति। वृद्धः तथैव अकरोत्। ततः राजा तम् आदिशत्, सर्वानपि कागदखण्डान् सङ्गृह्य भवान् श्वः मम समक्षम् आनयेत्। एकोऽपि खण्डः परित्यक्तः न भवेत् इति। वृद्धः द्वितीये दिने खण्डान् गृहीत्वा राजानं दृष्ट्वा उक्तवान्, महाराज, सर्वेषां खण्डानां सङ्ग्रहणे अहं न शक्तः, यतः पवनवेगः तीव्रः आसीत्। केचन पवनेन क्वापि नीताः, ते न प्राप्ताः एव इति। तदा राजा अवदत्, वचनानि अपि कागदखण्डाः इव एव भवन्ति। एकस्य मुखात् निर्गताः ते अन्येषां मुखानि कथं प्राप्नुवन्ति इत्यस्य अवगमनमेव दुष्करम्। अत एव यस्य विषयस्य पूर्णज्ञानम् अस्माकं न स्यात् तस्य विषये असमीचीनं वचनं कदापि न वक्तव्यम्। वृद्धेन स्वस्य दोषम् अङ्गीकृत्य क्षमायाचना कृता।